महेशां ऋषिगिरिनिभां चारुचन्द्रावदन्धां रत्नाकल्पोज्ज्वलाङ्गां प्रशमृगवराभीतिहस्तं प्रसन्नां पद्माशीनं समन्तासुतमुरगणैर्व्याघ्रवृत्तिवशानं विश्वाद्यं विश्ववन्द्यं निखिलवैरं पञ्चमग्रं त्रिनेत्रम् ओम मनो ज्योतिर्युखदामादिजप्रतिगणमन्दनोतुर्धन्यकृतकोशमिमन्ददातु विश्वे देवासयमादयन्तामो प्रतिष्ठा ओम हृदयाय नमः ओम वज्रिहमिदाजनानं प्रतिधेनुं विवायतीं क्वाचम्म योवायैव प्रव्यामुद्यानाः प्रवानुशेस्त्रेणा कमच्छो ओम शरीरे स्वाहा मूर्धानन्दीवोरदिं पृथिव्या वैश्वानरप्रदाजातमग्निम् कविंगो सम्राजमतीतं जनानुमासन्नपातं जनयन्त देव ओम शिखाय ओषडां वर्माणि ते वर्मणाच्छादयामि होमद्वाराजामृतेनानुमतामः नत्यग्रन्तो जयन्तन्त्वानु देवामदन्तु ओम कवचाय ओम विश्वतचक्रुरतविशोदं खविशोदं वावृतविशोदश्वादः माव्यान्तमति सम्पत्तिते द्यावा भूमि जनयन्त देव नेत्रयाय ओषडां मानसोकेतने मानाय विकिमानो भोगमानो शरणपुरिका मानो विरानुत्रुपादवदिवे एकमन्तो सदमित्वा हवामहे अस्त्राय फट यथा देवी तथा देहे प्राणाय स्वापानाय युवाव्यानाय युवाम्बे हम्बिकं बालके नमानादि कच्छनाशक्ति स्वकाशूद्रिकां खाम्बीलवासिनीं हरिः ओं गणानन्द्वा गणपतिगो हवामहे प्रियाणान्त्वा प्रियपतिगो हवामहे निधिनान्त्वा निधिपतिगो हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री तिष्ठो जगदनुष्ठो पङ्क्ता च बृहत्तुष्णिहाककुसूचिभिः सम्यन्तुत्वा द्विपदा च सुपदा त्रिपदा च चतुर्पदाः विच्छन्दा च चतुर्छन्दाः सूचिभिः सम्यन्तुत्वा ओं सहस्तोमाः सछन्दसावृत सप्रमारेकय सप्तदेव्याः पूर्वे गामन्तामन्युदिच्च धीरा अन्वाले विदेरत्यो नरश्मीना ओं जजाग्रतो दूरमुदेति देवन्ततुषुतसे तथेवेति दुरन्गमन् ज्योतिर्कां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु तेन कर्माण्यपशोमनिकीनो जग्ने कुर्वन्ति विदते कुधीराः जतपूर्वे चक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यतप्रज्ञानमुत्तजेतो वृत्तिश्च ज्योतिरन्तमृतं प्रजासु जस्मादां देते किञ्चन कर्मे क्रियन्ते तन्मे मनः शिवसङ्कल्पमस्तु तेनेदं बुधं भुवनं भविष्यत् परिगृहीतं रेतं सर्वं तेने जिज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ते च चामा जजुगुखी यस्मिन् प्रतिष्ठिता रतना भाविवाराः यस्मिन् जिष्टकु सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुकारतिरस्वा निवेदन मनुख्या निलीयते भीषु बीर्वाजीनिव यत प्रतिष्ठा जड चिरंजविष्ठं धन्मे मनः शिवसङ्कल्पमस्तु हरिः ओं सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपातः सभूमिगो सर्वतः स्मृत्वा तिष्ठदशाङ्गुलं पुरुष एवेदगो सर्वं तद्भूतं जच्च भाव्यं मौतामृतत्वशेषान् चदन्नेनातिरोहति एतावान् च महिमातो जयां च पूरुकः पादो च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदेत् पुरुषः पादो चेहा भवत् पुनः ततो विख्वं व्यक्रामचाचनान् च ने अभिततो विराड जायत विराज अधिपूरुकः स जातो अत्यरिच्यत पश्चात् भूमिमतो पुरः तस्माद् सर्वहुतः सम्भृतं प्रेकदाजम् अपचुंस्तां चक्रे वायव्यनारण्याग्राम्यां च तस्माद् सर्वहुतरे च सामानि जग्निरे छन्दा घोषि जग्निरे तस्माद् जायत तस्माद्